ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान् श्रृण्वन्नूतिभिः सीदसादनम् ॐ श्रीमहागणपतये नमः। ॐ जातवेदसे सुनवाम सोममरादि यतो निदघादिवेदः सनः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं दुरिदात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्म फलेषु दुष्टाहां दुर्गां देवीं शरणमहं प्रपद्ये सुधरसिधरसे नमः। अग्नेत्रं पारयानव्यो अस्मान् स्वस्तिभिरधि दुर्गाणि विश्वाः पूश्च पृथ्वी बहुलान उर्वी भवादोगाय तनयाय संयोः विष्णुनि नो दुर्गः दादवेद सिन्धुर्ननावादुरितादिवर्षी अग्नेहद्रिवन्मनसा गृणानोऽस्माकम् ओत्यविद तनूनां मृगनादिदहुं सगमानमुग्रमग्निहुं उवेम परमान् सदस्तात् सनः पर्षदति दुर्गाणि विश्वा क्षामद्देवो अधिदुरितात्यग्निः रत्नोषि गमीप्यो अत्वरेषु सनाश्च होदा नव्यश्च सत्सि स्वाञ्जाग्ने दनुवुं विप्रयस्वा स्तम्यां च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्र विष्णोरनु सञ्चरेम नागस्य पृष्ठमभि संवसानो वैष्णवीं लोकैः वा उदयन्ताम्। ॐ कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गी प्रचोदयात्। ॐ मेधा देवी जुषमाणानागात् विश्वाचि भद्रा सुमनस्यमाना वयाजुष्टानुदमाना दुरुक्तान् बृहत्पतेम विदते सुवीराः स्वयाजुष्ट ऋषिर्भवति ते विद्वया ब्रह्मा कदस्त्रीरुदत्वयाः वयाजुष्टच्चित्रं विन्दते वसु सानो जुषस्पद्रविणो न मेदे मेधां महीन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विना उपावादत्तां पुष्करस्रजा अप्सरासु जया मेधा कन्दर्वेषु जयन्मणः दैवी मेधा सरस्वती सामान मेधा सुरभिर् जुषदाहि स्वाहा ओमां मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगती जगन्या ऊर्जस्पदी वयसा पिण्वमाना सामां मेधा सुप्रतीका जुषन्तां मयि मेधां मयि प्रजां मयि यज्ञस्तेजो ददातु मयि मेधां मयि प्रजां महीन्द्र इन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो ब्राजो ददातु। ॐ आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सवितारथेन देवो यादिभुवना विपश्यन् अग्निं दूतं वृणीमहे होदारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुं येषा मीजे पशुपतिः पशूनां सदुष्पदामुदजद्विपदाम् निष्क्रीधोऽयं यज्ञियं भागमेदु रायस्पोषा यजमानस्य सन्तु ओमधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः। अग्निर्मोत्ता दिवः ककुट्पतिः पृथिव्या अयम् अपाहुं रेताहुं जिजिन्वति योना पृथिविभवान् रुक्षराणि वेचनि यज्जानः शर्म सप्रदाः क्षेत्रस्य पदिना वयहुं हिदेने वदयामसि कामस्त्वं बोषयिग्नुवा सनो मृडादीदृशे। ओमधिदेवता प्रत्यधिदेवता सहिताय अङ्गारकाय नमः। ॐ ब्रवशुक्राय भानवे भरद्वहुं हव्यं मदिं चात्मये सुभूतं यो दैव्यानि मानुषा
ణుష్ణందర్విష్ణాని విత్మనాజిగాది ఇంద్రాణి మాసు నారిషో సుపత్నీమకమశ్రవం నహ్యశ్యాపరం జన జర సామరతే పతి ఇంద్రం వో విష్పదస్పరిహ్వామహే జనేభ్యః అస్మాకమస్తు కేవలః ఓమదిదేవత ప్రత్యదిదేవత సగితాయ శుక్రాయ నమః आप्याय स्वसमे दुदे विश्वद सोम वृष्णियम बवाजस्त संगते अप्सु मे सोमो अब्रवीत अंतर्विश्वाणि भेषज अग्निंज विश्वशंभुवमावश्च विश्वभेषजीः गौरीमि माय सलिलानि दक्षत्येकपदी द्विपदी च सदृष्पदी अष्टापदी नवपदी बभूषी सहस्राक्षरा परमेभ्यो मन्ने ओमदिदेवता प्रत्यदिदेवता सगिताय सोमाय नमः उद्बुद्ध्य स्वाग्ने प्रतिजागृह्येण मिष्टा पूर्ते सर्वं श्रुतेतामयं च पुनः किण्वं कृत्वा विदधं युवानमन्वताहुं सीत्वैतन्तुमेदम् इदं विष्णुर्विचक्रमे त्रेधाणि दते पदम् समूढमस्य पाकुं सुरे विष्णो नराकमसि विष्णो पृष्ठमसि विष्णो स्नप्त्रेस्तो विष्णो स्थूरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा ओमदिदेवता प्रत्यदिदेवता सहिताय बुधाय नमः बृहस्पते अधियदर्यो अर्हात्युमद्विपादिक्रतुमज्जनेषु यद्दीद यच्चव सत्त प्रजात तदस्मा सुत्रविनं देहि चित्रम् इंद्रमर्पयिगपाहि सोमं नितचार्याते अभिवस्तुदस्य तव प्रणीति तव रूप तव चूरचर्मन्ना विवासन्ति कवयस्तु यज्ञाः ब्रह्मज्ञानं प्रथमं पुरस्तात् विसि मुक्तस्तु रुचो वेन आवहाम् सपुत्निया उपमापस्य विष्टः सदस्य योनिमसदस्य विवः ओमदिदेवता प्रत्यदिदेवता सहिताय बृहस्पतये नमः ओं चण्डो देवीरभिश्चय आपो भवन्तु वीतये संयोरभिस्रवन्तु नः प्रजापदे नत्वदेताम् यन्यो विश्वा जादानि परिता बभूव यत्कामास्तेजुहुमस्तन्नो अस्तु वयग्स्यामपतयोरयीनाम् इमं यमप्रस्तरमायि सीदाङ्गिरोभिपितुभिः संविधानः आत्मा मन्द्रः कविचस्त वह्न्वे नाराजन् कविशामादयस्व कया न चित्र आभुवधूरी सदा वृदः सखाः कया सशिष्टया वृदा आयंगौ पृष्ण्यक्रमे दसनन्मादरं पुनः वितरं च प्रयं शुभः यत्ते देवी निरुधिरा भवन्त तामग्रीपा स्वविचर्त्यं विदन्ते तद्विष्व्याम्यायुषो न मत्या तदा जीव विदुमत्ति प्रमुक्तः ॐ अधिदेवता प्रत्यधिदेवता सहिताय शनैश्चराय नमः।